हरिः ॐ श्री गुरुभ्यो नमः। ॐ ब्रह्मानन्दं परं सुखदं केवलं ज्ञानमूर्तिं दण्डवतीतं गगनसदृश्यं त्वम् अस्यादिलक्षणम् एकं नित्यं विमलाचलं सर्वदा साक्षिभूतं भवतीतं त्रिगुणरहितं सद्गुरुं त्वं नमामि। हरिः ॐ श्री गुरुभ्यो नमः। ॐ आखण्डमण्डलाकारं व्यक्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्री गुरुवे नमो नमः। अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मीलितं येन तस्मै श्री गुरुवे नमः। नमो अस्तु गुरुवे तस्मै इष्टदेवस्वरूपिणे यस्य वाक्य अमृतम् अन्तिवेशं संसारसङ्गीतम्।